अथ प्रथमकाण्डे द्वितीयप्रश्नः प्रारम्भः। ओन्नन्ददेवसे दीर्घायुत्वाय वर्चसकोषधेर्घाय स्वैनग्रस्वधिते मैनगुंहिगुंशेर्देवश्रोरेतानि प्रवपे स्वस्युत्तराण्यशीयापो अस्मान्मातरः सुन्धन्तु कृतेन नो कृतभुवः पुनन्तु विश्वमस्मत्प्रवहन्तु रिप्रमुदाभ्यश्रुचिरापोदये सोमस्य तनोरसि तनवन्ने पाहि महीनां पयोऽसि वच्चोधासि वच्चो मयि धेहि वृत्तस्य गणेनिकासि चक्षुष्पादसि चक्षुर्मे पाहि जित्पदिस्त्वा पुनातु वाक्पदिस्त्वा पुनातु देवस्त्वा सविता पुनात् तच्छत्रेण पवित्रेण वसो सूर्यस्य रश्मिभिस्तस्य ते पवित्रपदे पवित्रेण यस्मैकं पुने दक्षके यमावो देवास इमहे सत्यधर्माणोऽध्वरे त्वो देवास आगुरे यज्ञियासो हवामह इन्द्राग्नेद्या वा पृथिवी आपवोषधे स्वं दीक्षाणामधिपते सेहमासन्दं वाहि आगोत्ये प्रियज्ञये स्वाहा मेधायै मनसेज्ञये स्वाहा दीक्षायै तपसेज्ञये स्वाहा सरस्वत्यै पूष्णेज्ञये स्वाहा पो देवे बृहदेर्विश्वशम्भोत्या वा पृथिवी पूर्वन्तरिक्षं बृहस्पतिर्ना हविषा बृहाद स्वाहा विश्वे देवस्य नेतन्मर्ता वृणेत सख्यं विश्वे राय इषद्यं वृणेत पश्यसे स्वाहृत्सामयो शिल्पे स्थस्ते वामा रभेते मा वातमास्य यज्ञस्योदृज इमान्येक्षमाणस्य देवक्रतुं दक्षं वरुणसगुं शिशाधियादि विश्वादिरितातरेम सुधर्माणमधिनावगुरुहेमोऽग्रस्याङ्गिरस्योर्णं रदापोद्यं मे यच्छ पाहि मामाहिगुंसेर्विष्णो शर्मासि शर्म यजमानस्य शर्म मे यच्छ नक्षत्राणां मादिभाषात् पाहीन्द्रस्य योनिरसि मामाहिगुंसे कृष्येत्त्वा सुसस्यायै ेभ्यस्तोषदेभ्यस्तोभस्ता देवो वनस्पतिभोमा पाह्योदृज स्वाहा यज्ञं मनसा स्वाहाद्या वा पृथिवीभ्यागुस्वाहोरोरन्तरिक्षा स्वाहा यज्ञं वा दादारभे दैवेन्द्रियं मनामहे सुमृडीकामभिष्ट एव चोधान्यज्ञवाहसगोऽसु बालानो असद्वशे एवा मनो जाता मनो युजस्व दक्षा दक्षपिता रस्तेनः पान्तु तेन वन्तु तेभ्यो नमस्तेभ्य स्वाहाग्नेत्वगुंसुजागृहमयगुंसुमन्दिषीमहि गोपायुनः स्वस्थये प्रबुधेनः पुनर्दः अमग्ने व्रतवा असि देव आवर्त्येष्वा यज्ञेष्वीर्यः विश्वे देव अभिमामावृत्तम् भूषा सन्न्यासो मोराधसा देवः सवितावसोर्वसुदा वारास्ते यत्सोमा भूय परमा कृणन् भूत्या विराधिमाहमायुषा चन्द्रमसि मम भोगाय भव वस्त्रमसि मम भोगाय भवोऽस्रासि मम भोगाय भव हयोऽसि मम भोगाय भव शाकोऽसि मम भोगाय भव मेषोऽसि मम भोगाय भव वायवे त्वा वरुणाय त्वा निवृत्त्यै त्वा रुद्राय त्वा देवी ीरापो अपान्नपाद्योर्मिरह विश्व इन्द्रियावान्मदिन्दमस्तम् वोमावक्रमिषमच्छिन्नन्दम् पृथिव्या अनुग्रेशम् भद्रादविश्रेयप्रेः बृहस्पतिः पुर एताने अश्वसेमवस्य वरः पृथिव्या आरे शत्रून् कृणे सर्ववीर एदमगन्मदे वैलनम् पृथिव्या विश्वे देवायदजुषन्तपोर्वर्सामाभ्याङ्गजुषासन्तरन्तो रायस्पोषेण समिषामदेव युङ्गे शुक्रतमोरिदम् वर्चस्तया सम्भवभ्राजम् गच्छ जोरसि धृता मनसा दुष्टा विष्णवे तस्यास्ते सत्यसवसः प्रसवे वाचो यन्त्रमसीय स्वाहा शुक्रमस्य मधुमधिवैश्वदेवगो हविस्सूर्यस्य चक्षुरारहमग्ने रक्षणः कनीलिकान्यदे दशे भिरीयसे भ्राजमानो विभश्चिदाचिदसि मनासि धेरसि दक्षिणासि यज्ञयासि क्षत्रियास्यदिकरस्य वयदस्येष्णेसानसुप्राजी सुप्रदीति सम्भव मित्रस्त्वा प्रतिबध्नातु घोषाध्वनः पाद्विन्द्रायाध्यक्षायानुत्वा मातामन्यतामनु पितानुप्रादासर्भ्यो न सहासयोसा देवि देवमध्येहीन्द्राय सोमनो रुद्रस्त्वा वर्तयतु मित्रस्य पथा स्वस्ति सोमसखापनरेः सहरय्या।
ृत्रोपसभिराजिवेदपृथिव्यास्वामोर्ध्यम् नाजिगर्मिदेवरिलिखिताग्रीवाभिवृन्दामि योऽस्मान्नेष्ठीञ्च वयम् विष्म इदमस्य ग्रीवाभिवृन्दान्यस्मेरायस्त्वेरायस्तोतेरायस्सन्दे विदेव्योर्वस्यापश्य स्वत्पष्टीमजीते सुरेयसुरे तारे तोग्रीरम् विदेयतव सन्दृशिमाह गोरायस्पोषेण व्योषम् अंश पृच्छ्यताम् परुषा परगन्धस्ते काममवतमदायरसो अच्युतो वाच्योऽसि शुक्रस्ते ग्रहोऽभिक्रतमत्यामि सत्यसवसगोरत्कथामभिप्रियम् मतिमोर्धायस्यामदिर्भादिद्युदत्सवीम निहिरण्यपाणिरमिमेत सुकृतः ्यस्त्वा प्राणाय त्वा व्यानाय त्वा प्रियास्त्वमनुप्राणिः प्रियास्त्वामनुप्राणन्तो स्वन्दे क्रीणाम्योर्जस्वन्दम् वयस्वन्दम् वेद्यावन्दमभिमादशागो शुक्रन्दे शुक्रेण क्रीणामि चन्द्रम् चन्द्रेणामृतमृते सम्यक्ते गोरस्मे चन्द्राणि तपसस्तनोरसि प्रदापते वर्णस्तस्यास्ते सहस्रपोषम् पुष्यन्ताश्च रमेण पशुना क्रीणाम्यस्मे देवम् धर्मयुतेरायश्रयन्दामस्मे ज्योतिस्वामविक्रीणितमा मित्रो नये सुमित्रधा इन्द्रस्योरुमाविशदक्षिणपुशन् स्वानस्यानग्रस्वानभ्राजाङ्घारेबम्भारे हस्तवेदेव स्वमक्रेणास्तान् रक्षध्वम् मावोदभन् आयुषा स्वायुषो दोषधीनागोरसेनोत्पद्यस्य सुष्पेणोदस्सामृतागो खलु पूर्वन्तरिक्षमन्विष्यदित्या सदोऽस्यदित्या सदासीदास्तभ्राद्यामृषभो अन्तरिक्षममिमेतमनिमाणम् पृथिव्या आसीरुद्विश्वा भुवनानि सम्राग्विश्वेत्तानि वरुणस्य मृदानि वने शुभ्यन्तरिक्षम् तथा नवाजमर्वत्सक्रतम् वरुणो विक्ष्वज्ञम् दिविशौर्यमदधात् स्वममग्रावदत्यम् जातवेदसम् देवम् वहन्ति केतवः ऋषे विश्वाय सूर्यम् ेदन्दोरुषाः वनश्रू अवीरहनो ब्रह्मचोदनो वरुणस्य स्कम्भ नमसि वरुणस्य स्कम्भ सत्य नमसि प्रत्यस्तो वरुणस्य पाशः प्रच्यवस्व भुवस्व देविश्वान्यभिधामानि मात्वा परिपरे विदन्मात्वा परिबन्धिनो विदन्मात्वा वृता अगाय वामागन्धर्वो विश्वावसुरादगच्छेनो भूत्वा परापद यजमानस्य नो गृहे देवैः सर्गस्कृतम् यजमानस्य स्वस्तियज्ञस्य विबन्धामयस्मै स्वस्ति कामनेह संयेन विश्वाः परिद्विषो वृणक्ति विन्ददेव सुनमो मित्रस्य वरुणस्य चक्षसे महो देवा यदुर्गदूरे दृशे देवजा य केतवे दिवस्पुत्राय सूर्याय शकुंसदवरुणस्य स्कम्भ नमसि वरुणस्य स्कम्भ सत्यनमस्युन्मुक्तो वरुणस्य वाचः ष्णवे त्वा सोमस्यादित्यमधिष्णवे त्वादितेरादित्यमधिष्णवे त्वाग्नये त्वाराय स्वोषदाम्ने विष्णवे त्वाश्येनाय त्वा सोमभृते विष्णवे त्वाया ते धामानि हविषायिरन्ति ता ते विश्वापरिभूरस्तु यज्ञङ्गयस्मानप्रतरणस्वीयो वीरः प्रतरा सोमदुर्गानदित्या सदोऽसिदित्या देवानामपसश्चित्मध्यावतयेत्त्वा गृह्णामि परिवदये त्वा गृह्णामि तनोदत्रे त्वा गृह्णामि शाक्पराय त्वा गृह्णामि शक्मन्नोजिष्ठाय त्वा गृह्णाम्यनादृष्टमस्य नादृश्यम् देवानामोजोऽभिजस्ति वाहनभिजस्तेऽन्यमनमे दीक्षाम् दीक्षापदम् मन्यतामनतवस्तमस्पदङ्गदा सत्यमुपवेशमसविते माधा ंशस्ते देव सोमाप्यायतामिन्द्रायै कथनविध आदुभ्यमिन्द्रप्यायतामात्ममिन्द्रायप्याय स्वाप्याय यसखीन् संज्ञामेदया स्वस्ति ते देव सोम सत्यामशीयेष्टाराजप्रेषे भगायत्तमृतवादिभ्यो नमो दिवे नमः पृथिव्याग्ने प्रतपते त्वम् रतानाहामृतपदेशयामवतनोरेषा सा त्वयि यातवतनोरियमोसा मयि सहनो प्रतपते वृतनो याते अग्नेरुद्रियातनोस्तयानः पायुतस्यास्ते स्वाहायाते अग्नेयाशया रजाशयाः राशयातनोर्वरिष्ठागः परेष्ठो कृम्बचो अपावधे शुम्बचो अपावधे गुस्वाहा
उपाशुपुंसा सोदय सच्यता तेनुष्ठया कृणह्यह्रयाणा अयाते अग्ने समिधामिदेव प्रतिस्तोमगौ सस्यमानम् गृभाय नासो रक्षतः बाह्यस्मान् गृहो निदो मित्रमहोहवद्यात् रक्षोहणम् गाजनमाजि घर्म्यमित्रम् प्रतिष्ठमुपया विशर्मा विशानो अग्निः कृतभिः समिद्धः स नो दिवास ऋषः पातुमग्नम् विज्योतिषा बृहता भाध्यग्निराविर्विश्वानि कृणते महित्वा प्रादेवेर्माया सहते दुरे वाशिशिदेशम् ये रक्षसे विनिक्षे उदस्वानासो दिविशन्तग्ने स्थित्मायुधा रक्षसे हन्धवाहो मपदेजितस्य प्रदजन्ति भामानवरन्ते परिवाजो अदेवी इति कृष्णयजुर्वेदतैतिरीयशाखायाम् प्रथमकाण्डे द्वितीयः प्रश्नः समाप्तः।